ऐन्द्र्यादिवन्दितपते वरदेऽभीष्टकामदे। कामदेवर्चितेऽनन्ते रेणुकेऽम्ब नमोऽस्तु ते। एकवीरे निजाधारे रुचिरे सज्जनादरे। उदरे रेणुसञ्जाते रेणुकेऽम्ब नमोऽस्तु ते। करुणारससम्पूर्णे नयने सुस्मितानने। शोभने पाहि नो भीते रेणुकेऽम्ब नमोऽस्तु ते। वीरमातर्महादेवी त्वदन्या का परा भुवि। तारिणी दुर्गतोऽनन्ते रेणुकेऽम्ब नमोऽस्तु ते। राममातर्महामाये जमदग्निप्रियाभये। विजये वेदविनुते रेणुकेऽम्ब नमोऽस्तु ते। यैरर्चिते तव पदे ते धन्याः परमे पदे। निहितास्ते सुरनुते रेणुकेऽम्ब नमोऽस्तु ते। न त्वदन्या गतिर्देवी परमा खलु शाम्भवी। भुक्तिमुक्तिप्रदेशान्ते रेणुकेऽम्ब नमोऽस्तु ते। यः केशवेश्वरश्चापि सृष्टिस्थित्यन्तकारिणः। प्रसादादेव तेनन्ते रेणुकेऽम्ब नमोऽस्तु ते। जगदम्बे नमोऽस्तु रेणुके परिपाहीश्वरिणः सुभावुके। जयलाभयशप्रदे मुदे स्तुतिरेषास्तु तवाखिलार्थदे। नावाहनं नार्चनपद्धतिं ते जाने न भक्तिं त्वयि मे भवान्तके। अथापि मां त्वां कुलदेवि भक्तं कुलोद्भवं पाह्यपि चार्थसक्तम्। मातापुरनिवासिन्याः श्रीदेव्याः स्तोत्रमुत्तमम्। यः पठेत् प्रयतो भक्त्या सर्वान् कामान् स आप्नुयात्। इति श्री वासुदेवानन्दसरस्वतीपण्डितविरचितं श्रीरेणुकास्तोत्रं सम्पूर्णम्।